विश्वमनोज्या ललितारित्या रमणीया अमृतवाणी संस्कृत भाषा अमृतवाणी संस्कृत भाषा नैवा क्लिष्टा न च कठिना नैवा क्लिष्टा न च कठिना। ओम नमो नमः। अद्य प्रार्थना सभायाः सञ्चालनस्य हीरेकम् अवसरं कक्षा षष्ठीः प्राप्तवती। अस्माकं प्रार्थना सभायाः विषयः अस्ति संस्कृते वाक्यानि तथा संस्कृतभाषायाः महत्त्वं च। मित्राणि, अस्माकं जीवने विचाराणाम् अत्यधिकं महत्त्वं भवति। शुभविचारी जीवनम् उत्कर्षं भवति, अशुभविचारी पतनं भवति। अतः एकेन सुविचारेण सह आगच्छति शौर्यवर्धन भ्राताजी। ओम नमो नमः। एकेन सुविचारेण सह अहं शौर्यवर्धनः। मम सुविचारः अस्ति मुण्डे मुण्डे मतिर्भिन्ना कुण्डे कुण्डे नवं पयः जातौ जातौ नवाचारा नवा वाणी मुखे मुखे। अर्थात भिन्न भिन्न मस्तिष्क में भिन्न भिन्न मति होती है। भिन्न भिन्न सागरों में भिन्न भिन्न प्रकार का पानी होता है। भिन्न भिन्न जगहों के लोगों में भिन्न भिन्न जीवन शैलियाँ होती हैं और भिन्न भिन्न मुखों से भिन्न भिन्न वाणियाँ निकलती है। अहम पुनः वदामि मुण्डे मुण्डे मतिर्भिन्ना कुण्डे कुण्डे नवं पयः जातौ जातौ नवाचारा नवा वाणी मुखे मुखे। धन्यवादः धन्यवादः। भवतां दिनं देवभाषामयं भूयात्। धन्यवादः भ्राताजी। अति उत्तमं सुविचारः। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। अर्थात कोई भी कार्य उद्यम अर्थात मेहनत से ही पूरा होता है। बैठे बैठे हवाई किले बनाने से नहीं, अर्थात सिर्फ सोचने भर से नहीं। ठीक उसी प्रकार सोते हुए शेर के मुंह में हिरण अपने आप नहीं चला जाता। इसलिए हमें परिश्रम अर्थात पुरुषार्थ अखंड प्रचंड पुरुषार्थ करना चाहिए। अत्र तत्र सर्वत्र सर्वदा विविधाः घटनाः भवन्ति। अतः अधुना देश विदेशस्य गतिविधिभिः अवगतं कारयितुम् आगच्छतः आदित्य एवं अर्णव भ्रातृ। ओम नमो नमः। आवां भक्तां सर्वेषां समक्षे देश विदेशस्य गतिविधिभिः अवगतुं कारयितुं प्रस्तुतो स्वः। सर्वप्रथम केचन अन्ताराष्ट्रीय समाचाराः। प्रधानमंत्री नरेंद्र मोदी प्रोफेसर मोहम्मद यूनुस इत्यस्मै बांग्लादेशस्य अन्तरिम सर्वकारस्य उत्तरदायित्वं स्वीकृत्य अभिनन्दनं कृतवान्। जापान देशे 7.1 परिमाणस्य भूकम्पस्य अधिकस्य अनन्तरं प्रमुखस्य चेतावनी ददतः। विदेश मंत्री डॉक्टर एस जयशंकरः अद्य ब्रिटिश विदेश मंत्री डॉक्टर डेविड लैम्बी इत्येन सह बांग्लादेशस्य पश्चिमेशियाः च स्थितिविषये चर्चां कृतवान्। केचन राष्ट्रीयसमाचाराः। सर्वोच्च न्यायालयेन आबकारी नीति प्रकरणे आम आदमी पक्षस्य नेता मनीष सिसोदिया इति जमानतः प्रदत्तः। भारतीय जनता पार्टी 11 दिनाङ्कतः 13 दिनाङ्कपर्यन्तं तिरंगा यात्रा इति सर्वेषु विधानसभा क्षेत्रेषु इति कार्यक्रमस्य आयोजनं करिष्यति। केचन क्रीडा समाचाराः। पेरिस ओलंपिक क्रीडायां रजत पदक प्राप्त नीरज चोपड़ा कांस्य पदक विजयाय च भारतीय हॉकी दलस्य लोकसभायाम् अभिनन्दनम् अकरोत्। पेरिस ओलंपिक 2024 मध्ये भारतीय हॉकी दलेन 52 वर्षेभ्यः अनन्तरं प्रथमवारं क्रमशः द्वितीयम् ओलंपिक कांस्य पदकं प्राप्तम्। केचन आचार्यकुलस्य समाचारः। भारतीय स्वतंत्रता दिवसस्य उपलक्ष्य पतंजलि योगपीठ आचार्यकुलम् अपि स्वप्रतिभा प्रदर्शन करिष्यति। रक्षाबंधन श्रावणी पर्व उपलक्ष्य आचार्यकुले नव आगन्तुकानां ऋषिकुमाराणाम् उपनयन वेदानां संस्कारः च भविष्यति। धन्यवादः। भवतां दिनं देवभाषामयं भूयात्। धन्यवादः भ्रातरौ। अमृतं संस्कृतं मित्र सरसं सरलं वचः एकता मूलकं राष्ट्रे ज्ञान विज्ञान पोषकम्। इदानीम् अहं संस्कृत भाषायाः महत्त्वस्य उपरि एकेन भाषणेन सह आह्वयामि चिराग एवं मोक्ष भ्रातरौ। ओम नमो नमः। आवां भवतां समक्षे एकेन भाषणेन सह उपस्थितौ स्वः। संस्कृत भाषा विषयस्य सर्वासु भाषासु प्राचीनतमा सर्वोत्तम साहित्य संयुक्ता च अस्ति। वर्तमान समय
विश्वे सर्वाधिक शब्दाः संस्कृते एव सन्ति। संस्कृते 102 अरब 78 करोड़ 50 लाख शब्दाः सन्ति। प्राचीन समय एषैव भाषा सर्वसाधारणा आसीत्। सर्वे जनाः संस्कृतभाषाम् एवं वदन्ति स्म। सर्वे प्राचीनग्रन्थाः चत्वारो वेदाश्च संस्कृतभाषामेव सन्ति। संस्कृतभाषा भारतराष्ट्रस्य एकतायाः आधारः अस्ति। संस्कृतभाषा स्वरूपं पूर्णरूपेण वैज्ञानिका अस्ति। संस्कृतभाषा एव भारतराष्ट्रस्य प्राणभूता भाषा अस्ति। राष्ट्रस्य ऐक्यं च साधयति। जीवनस्य सर्वसंकारेषु संस्कृतस्य प्रयोगः भवति। महाकवि कालिदासः, वाल्मीकिः, बाणभट्टः प्रत्येकः संस्कृतस्य अमरपूताः सन्ति। संस्कृतभाषा व्यावहारिकी भाषा आसीत्। संस्कृतभाषा ज्ञानम् अति आवश्यकम् अस्ति। संस्कृतभाषा साहित्यम् अति विशालम् अस्ति। संस्कृतभाषा सा न कठिन अपितु अति सरला अस्ति। सा इयं भाषा सम्पन्ना अस्ति। अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयं, येन मनुष्यस्य समाजस्य च परिष्कारः भवेत्। धन्यवादः। भवतां दिनं शुभमङ्गलं देवभाषामयं च भूयात्। धन्यवादः भ्रातरौ, अति उत्तमं भाषणं। शशिना शोभते रात्रि, सृष्टि सूर्येण शोभते, सत्येन शोभते वाणी, सदाचारेण जीवनम। अर्थात चंद्रमा से रात शोभित होती है, सृष्टि सूर्य से शोभित होता है, सत्य से वाणी शोभित होती है तथा जीवन सदाचार से शोभित होता है। अधुना अहं केचन संस्कृत ध्येय वाक्यै सह आह्वयामि तेजस एवं स्पर्श भ्रातरौ। ओम नमो नमः। अद्यावं भवतां समक्षे केचन संस्कृतवाङ्मया स्वीकृतं ध्येयवाक्येन सह प्रस्तुतौ स्वः। मम प्रथमः ध्येयवाक्यमस्ति काशी हिंदू विश्वविद्यालयस्य ध्येयवाक्यमस्ति विद्ययामृतमश्नुते। मम द्वितीयः ध्येयवाक्यमस्ति अखिल भारतीय आयुर्विज्ञान संस्थान इत्यस्य ध्येयवाक्यमस्ति शरीरमाद्यं खलु धर्म साधनम्। मम तृतीयः ध्येयवाक्यमस्ति पतञ्जलि विश्वविद्यालयस्य इत्यस्य ध्येयवाक्यमस्ति सा प्रथमा संस्कृति विश्ववाराः। मम चतुर्थः ध्येयवाक्यमस्ति आर्यसमाजस्य इत्यस्य ध्येयवाक्यमस्ति कृणवन्तो विश्वमार्यम्। मम पञ्चमः ध्येयवाक्यमस्ति वायुसेनायाः इत्यस्य ध्येयवाक्यमस्ति वयं स्पर्शं दृष्ट्वम्। मम षष्ठः एवं अन्तिमः ध्येयवाक्यमस्ति थलसेनायाः इत्यस्य ध्येयवाक्यमस्ति सेवास्माकं धर्मः। मम सप्तमः ध्येयवाक्यम् अस्ति काङ्गडी गुरुकुल विश्वविद्यालयस्य ध्येयवाक्यम् अस्ति ब्रह्मचर्येण तपसा मृत्युमपागनत्। मम अष्टमः ध्येयवाक्यम् अस्ति केन्द्रीय माध्यमिक शिक्षा बोर्डस्य CBSE इत्यस्य ध्येयवाक्यम् अस्ति अस्तो मा सद्गमय। मम नवमः ध्येयवाक्यम् अस्ति आर्यवीरदलस्य ध्येयवाक्यम् अस्ति अस्माकं वीरा उत्तरे भवन्तु। मम दशमः ध्येयवाक्यम् अस्ति भारत सर्वकारस्य ध्येयवाक्यम् अस्ति सत्यमेव जयते। मम एकादशः ध्येयवाक्यम् अस्ति नौसेनायाः इत्यस्य ध्येयवाक्यम् अस्ति शन्नो वरुणः। मम द्वादश एवं अन्तिमः ध्येयवाक्यम् अस्ति गीता परिवारस्य ध्येयवाक्यम् अस्ति विद्याधर्मेण शोभते। धन्यवादः। भवतां दिनं संस्कृत भाषामयं देवभाषामयं च भूयात्। धन्यवादः भ्रातरौ। पुस्तके पठितः पाठः जीवने नैव साधितः, किं भवेत् तेन पाठेन जीवने यो न सार्थकः। अर्थात यदि पुस्तक में पढ़े गए पाठ का जीवन में उपयोग नहीं किया गया तो ऐसा पाठ पढ़ के जीवन में क्या लाभ। यत प्रकाशान्धकारं नष्टं करोति तथैव ज्ञानम् अपि अज्ञानं नष्टं करोति। अतः भवतां ज्ञानवर्धनाय प्रश्नोत्तरैः सह आह्वयामि आयुष्मान भ्राताजी। ओम नमो नमः। केचन प्रश्नोत्तरैः सह अहम् आयुष्मान। मम प्रथमः प्रश्नः अस्ति एम्स् इत्यस्य संस्कृतपूर्णनाम किम् अस्ति? कोऽपि न जानाति? अहं पुनः पृच्छामि एम्स् इत्यस्य संस्कृतपूर्णनाम किम् अस्ति? सम्यक् उत्तरमस्ति अखिल भारतीय आयुर्विज्ञान संस्थान। मम द्वितीयः प्रश्नः अस्ति आर्यसमाजस्य ध्येयवाक्यं किम् अस्ति? भवतां सर्वेषाम् उत्तरं सम्यक् अस्ति। सम्यक् उत्तरमस्ति कृणवन्तो विश्वमार्यम्। मम तृतीयः प्रश्नः अस्ति भारत सर्वकारस्य ध्येयवाक्यं किम् अस्ति? सत्यमेव जयते। भवतां सर्वेषाम् उत्तरं सम्यक् अस्ति। सम्यक् उत्तरमस्ति सत्यमेव जयते। मम चतुर्थः प्रश्नः अस्ति थलसेनायाः ध्येयवाक्यं
अहं पुनः पृच्छामि, थलसेनायाः ध्येयवाक्यं किमस्ति? न भगिनीजी, सम्यक् उत्तरमस्ति, सेवा अस्माकं धर्मः। मम पञ्चमः प्रश्नः अस्ति, वर्तमानसमये कस्मिन् भाषायां सर्वाधिकाः शब्दाः भवन्ति तदा कति सन्ति? संस्कृत 1,50,00,000 अपूर्णः। संस्कृत भाषा 1,50,00,000। अहो महोदाश्चर्य, संस्कृतं पठन्ति तथैव न जानाति? सम्यक् उत्तरमस्ति, संस्कृत भाषा 102,78,50,00,000। मम षष्ठमः एवं अन्तिमः प्रश्नः अस्ति, आचार्यकुलमस्य ध्येयवाक्यं सा प्रथमा संस्कृतिविश्ववारा कस्मात् वेदात् स्वीकृतमस्ति? भवतां सर्वेषाम् उत्तरं सम्यक् अस्ति। सम्यक् उत्तरमस्ति यजुर्वेदः। धन्यवादः। भवतां दिनं शुभं मङ्गलं विवेकमयं वैज्ञानिकं च भूयात्। धन्यवादः भ्रातृजी। संस्कृत भाषायाः महत्त्वं गीतरूपेण गातुम् आगच्छन्ति अस्माकं कक्षायाः मञ्चे उपस्थिताः सर्वे छात्राः। कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतं, सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतं, मुनिजनवाणी कविजनवाणी प्रियजनवाणी संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं, वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं, स्थाने स्थाने भारतदेशे सदने सदने संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। मुनिजनवाञ्छा कविजनवाञ्छा प्रियजनवाञ्छा संस्कृतं, मुनिजनवाञ्छा कविजनवाञ्छा प्रियजनवाञ्छा संस्कृतं, वदने वदने कार्यक्षेत्रे वार्तालापे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कंठे कंठे संस्कृतं, कंठे कंठे संस्कृतं। वदतु वदतु। धन्यवादः। भवतां दिनं शुभमङ्गलं संस्कृतमयं च भूयात्।